बोलानि बान्धो ओम ऐश्वर्यमस्तु ओम दक्षिणा बान्धो ओम बहुधनं चास्तु ओम शान्तिः पुष्टिस्तुष्टिः श्रीर्यशो विद्याविनयो बहुपुत्रं चायुष्यं चास्तु यं कृत्वा सर्ववेदयज्ञक्रियारम्भः सभासो वनः प्रवर्तन्ते तमहमङ्गारामादिं कृत्वा ऋग्यजुषामाधर्वशीर्षभजनं ऋग्महो मतं समनज्ञातः भवतुरनुज्ञातः पुण्यं पुण्याहं वाच्यष्ये ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षविरजत्राः स्थिरैरङ्गैस्तष्टुवांसस्तनोर्वसेमहि देवहितं जदायुः ओम दीर्घायुस्त औषधे खनिता जस्मै चत्वाघनाम्यहम् अतो त्वं दीर्घायुर्भूत्वा यदखल्पसा विरोहदाता न च तद्रक्षागुंसिना पिशाचास्तरन्ते देवानामोजः प्रथमजगुं यमेतद्यो विवर्तिदाक्षायण हिरण्यगुंसदेवेः कृणते